वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम्। ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु कुरु स्वाहा। वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम्। ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु कुरु स्वाहा। वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम्। ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु कुरु स्वाहा। वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम्। ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु कुरु स्वाहा। वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम्। ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु कुरु स्वाहा। वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम्। ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु कुरु स्वाहा।
वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम् ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु कुरु स्वाहा। वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम् ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु कुरु स्वाहा। वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम् ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु कुरु स्वाहा। वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम् ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु कुरु स्वाहा। वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम् ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु कुरु स्वाहा। वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम् ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु कुरु स्वाहा। वक्त्रं क्वते सुरनरोरगनेत्रहारी
निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम् ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु कुरु स्वाहा। वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम् ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु कुरु स्वाहा। वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम् ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु कुरु स्वाहा। वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम् ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु कुरु स्वाहा। वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम् ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु कुरु स्वाहा। वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम् ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु कुरु स्वाहा। वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम्
बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम्। ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु गुरु स्वाहा। वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम्। ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु गुरु स्वाहा। वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम्। ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु गुरु स्वाहा। वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम्। ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु गुरु स्वाहा। वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम्। ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु गुरु स्वाहा। वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम्। ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु गुरु स्वाहा। वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य
यद्वासरे भवति पाण्डुपलाशकल्पम् ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु गुरु स्वाहा। वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम् ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु गुरु स्वाहा। वक्त्रं क्वते सुरनरोरगनेत्रहारी निःशेषनिर्जितजगत्त्रितयोपमानम् बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम् ॐ ह्रीं अर्हं नमो उजुमदीनं झौं झौं नमः स्वाहा। ॐ ह्रीं श्रीं हं सः ह्रौं ह्रां ह्रीं द्रां द्रीं द्रौं द्रः द्रः मोहिनी सर्वजनवश्यं कुरु गुरु